श्रीगणेशाय नमः। श्री सरस्वत्यै नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्री गुरुदत्तात्रेयाय नमः। दत्तात्रेय समारम्भां नृसिंहादिकमध्यमां सच्चिदानन्दपर्यन्तं वन्दे गुरुपरम्परां। गणपति गुरुमेकं सच्चिदानन्दरूपं विबुधनिवहसेवं योगमार्गादिरूढं शरणमुपगतानां आर्तिसङ्खात्रिवज्रं मम हृदय निवासं भक्तिनम्रो नमामि। श्री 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 गणपति सच्चिदानन्द सद्गुरोभ्यो नमः। రమ్య గారు ఉన్నారా? ఉన్నాను మేడం, చెప్పండి. 13th కదా? అవునండి. పంచైతాని మహాబాహో పంచైతాని మహాబాహో పంచైతాని మహాబాహో కారణాని నిబోధ మే కారణాని నిబోధ మే కారణాని నిబోధ మే సాంఖ్యే కృతాంతే ప్రోక్తాని సాంఖ్యే కృతాంతే ప్రోక్తాని సాంఖ్యే కృతాంతే ప్రోక్తాని సిద్ధయే సర్వకర్మణాం సిద్ధయే సర్వకర్మణాం సిద్ధయే సర్వకర్మణాం పంచైతాని మహాబాహో కారణాని నిబోధ మే పంచైతాని మహాబాహో కారణాని నిబోధ మే పంచైతాని మహాబాహో కారణాని నిబోధ మే సాంఖ్యే కృతాంతే ప్రోక్తాని సిద్ధయే సర్వకర్మణాం సాంఖ్యే కృతాంతే ప్రోక్తాని సిద్ధయే సర్వకర్మణాం సాంఖ్యే కృతాంతే ప్రోక్తాని సిద్ధయే సర్వకర్మణాం పంచైతాని మహాబాహో కారణాని నిబోధ మే సాంఖ్యే కృతాంతే ప్రోక్తాని సిద్ధయే సర్వకర్మణాం పంచైతాని మహాబాహో కారణాని నిబోధ మే సాంఖ్యే కృతాంతే ప్రోక్తాని సిద్ధయే సర్వకర్మణాం పంచైతాని మహాబాహో కారణాని నిబోధ మే సాంఖ్యే కృతాంతే ప్రోక్తాని సిద్ధయే సర్వకర్మణాం అధిష్టానం తథా కర్త అధిష్టానం తథా కర్త అధిష్టానం తథా కర్త కరణం చ పృథగ్విధం కరణం చ పృథగ్విదం కరణం చ పృథగ్విదం వివిధాశ్చ పృథక్ చేష్టాః వివిధాశ్చ పృథక్ చేష్టాః వివిధాశ్చ పృథక్ చేష్టాః దైవం చైవాత్ర పంచమం దైవం చైవాత్ర పంచమాం దైవం చైవాత్ర పంచమం దైవం చైవాత్ర పంచమం. ఓకే. అధిష్టానం తథా కర్త కరణం చ పృథగ్విధం అధిష్టానం తథా కర్త కరణం చ పృథగ్విదం అధిష్టానం తథా కర్త కరణం చ పృథగ్విదం వివిధాశ్చ పృథక్ చేష్టాః దైవం చైవాత్ర పంచమం వివిధాశ్చ పృథక్ చేష్టాః దైవం చైవాత్ర పంచమం వివిధాశ్చ పృథక్ చేష్టాః దైవం చైవాత్ర పంచమం అధిష్టానం తథా కర్త కరణం చ పృథగ్విధం వివిధాశ్చ పృథక్ చేష్టాః దైవం చైవాత్ర పంచమం
अधिष्ठानं तथा कर्ता करणं च पृथग्विदं विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमम् अधिष्ठानं तथा कर्ता करणं च पृथग्विदं विविधाश्च पृथक् चेष्टाः दैवं चैवात्र पञ्चमम् శరీర మేడం ఇవి ధా చానా చెమెలిక శానా మేడం మెలికస శాకు ఒత్తే ఉందా ఒట్టి మెలిక శానే మేడం ఆహా మెలికసాకి చావొత్తు అంతే ఒత్తులు ఏం లేవు మా కుత్త చా ఉందన్నమాట అందుకని ధాకు కూడా ఉందిగా మేడం ఒత్తు వివిధ ఆ, ధా- దాకు ఉంది కదా ఒత్తు ఒత్తుంది ఠాకి ఉంది ఆ, ఆ. ఓకే మేడం జై గురు శరీరవాङ्मनोभिर्यत् शरीरवाङ्मनोभिर्यत् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः कर्म प्रारभते नरः कर्म प्रारभते नरः न्याय्यं वा विपरीतं वा न्याय्यं वा विपरीतं वा न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः पञ्चैते तस्य हेतवः पञ्चैते तस्य हेतवः शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः शरीरवाङ्मनो వాంగ్నో అండి వాంగ్మనోన వాంగ్నో ఆహా అది గా పలకూడదు వాంగ్మనం అంటే కొంచెం ఓకే ఓకే గొంతులోకి వెళ్ళాలి మొన్న చెప్పారు కదా గొంతు అలాగని. లోపలికి ఓకే వెళ్తారు. शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् तत्रैवं सति कर्तारम् तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः आत्मानं केवलं तु यः आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् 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 न स पश्यति दुर्मतिः न स पश्यति दुर्मतिः न स पश्यति दुर्मतिः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः
तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावः यस्य नाहं कृतो भावः यस्य नाहं कृतो भावः बुद्धिर्यस्य न लिप्यते बुद्धिर्यस्य न लिप्यते बुद्धिर्यस्य न लिप्यते हत्वापि स इमाल्लोकान् हत्वापि स इमालोकान् हत्वापि स इमालोकान् न हन्ति न निबध्यते न हन्ति न निबध्यते न हन्ति न निबध्यते यस्य नाहङ्कृतो भावः बुद्धिर्यस्य न लिप्यते यस्य नाहं कृतो भावः बुद्धिर्यस्य न लिप्यते यस्य नाहं कृतो भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमाल्लोकान् न हन्ति न निबध्यते हत्वापि स इमाल्लोकान् न हन्ति न निबध्यते हत्वापि स इमाल्लोकान् न हन्ति न निबध्यते यस्य नाहङ्कृतो भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमालोकान् न हन्ति न निबध्यते यस्य नाहं कृतो भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमाल्लोकान् न हन्ति न निबध्यते यस्य नाहं कृतो भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमाल्लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता ज्ञानं ज्ञेयं परिज्ञाता ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना त्रिविधा कर्म चोदना त्रिविधा कर्म चोदना करणं कर्म कर्तेति करणं कर्म कर्तेति करणं कर्म कर्तेति त्रिविधः कर्म सङ्ग्रहः त्रिविधः कर्म संग्रहः त्रिविधः कर्म संग्रहः ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म सङ्ग्रहः करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म सङ्ग्रहः ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च ज्ञानं कर्म च कर्ता च
ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने प्रोच्यते गुणसङ्ख्याने यथावच्छृणुतान्यपि यथावच्छृणुतान्यपि ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावच्छृणुतान्यपि प्रोच्यते गुणसङ्ख्याने यथावच्छृणुतान्यपि प्रोच्यते गुणसङ्ख्याने यथावच्छृणुतान्यपि ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावच्छृणुतान्यपि ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावच्छृणुतान्यपि ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावच्छृणुतान्यपि सर्वभूतेषु येनैकम् सर्वभूतेषु येनैकम् भावमव्ययमीक्षते भावमव्ययमीक्षते अविभक्तं विभक्तेषु अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् तज्ज्ञानं विद्धि सात्विकम् सर्वभूतेषु येनैकं भावमव्ययमीक्षते सर्वभूतेषु येनैकं भावमव्ययमीक्षते सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् జై గురుదత్త థ్యాంక్ యూ రమ్య గారు జై గురుదత్త మేడం జయ గురుదత్త మేడం 20వ శ్లోకంలో 4వ